करोति त्रि पुत्री तिष्ठतु तिष्ठतु द्रोणीं ददातु नाना माता अहं कर्तुं शक्नोमि इदानीम् एतादृशं कार्यं न करणीयम् ये न केवलं तव अपितु मम पौत्रस्य महती हानि भवेत् अतः भवत्याः कृते किमपि आवश्यकं मां सूचयतु अस्तु माता पुत्री भवती विश्रान्तिं स्वीकरोतु मम पूर्ण विश्वासः अस्ति अस्मिन् पर्याये अवश्यमेव पौत्रं दास्यति अस्माकं गृहस्य ज्येष्ठा देवी अस्ति गच्छतु गच्छतु मानसिंह नमस्ते नमस्ते वैद्य महोदय नमस्ते नमस्ते उपविशतु का समस्या महोदय न अवगच्छामि कथं वदामि इति चिंता मास्तु निसंकोचं भवतः समस्या वदतु महोदय सा मम पत्न्याः गर्भे पुत्री वर्धते उत्तमम् एषः तु संतोषजनकः विषयः अत्र का समस्या नास्ति महोदय गर्भे कन्या शिशुः अस्ति अर्थात् भवान् गर्भपरीक्षणं कृतवान् भवान् न जानाति एषः महापराधः अस्ति भवतः कारागारवासः अपि भवेत् नहीं नहीं महोदय क्षम्यतां क्षम्यतां मम कन्यायाः विषये चिन्ता नास्ति भवती तु जानाति अद्यतनीय समाजे बालिकानां का स्थितिः अग्रे कदाचित् तस्याः उपरि अत्याचारादिकं भवेत् तर्हि भवती तु जानाति अहम् अत्यन्त अधना अस्मि पुत्र्याः वर्धनं पुनश्च तस्याः विवाहः अस्माकं स्तरे न भवति अहं भवतः वचनम् अवगतवती भवान् वृथा एतत् सर्वं चिन्तयति समाजे सर्वदा एवमेव न भवति न न महोदय कृपया नहीं नहीं अहम् एका महिला अस्मि अहम् एतत् पापम् आचरितुं न शक्नोमि भवान् गच्छतु श्रुणोतु इदानीं पुत्री ज्येष्ठा जाता तस्याः विवाहः अपि करणीयः इदानीं तु दिनं चलितुमेव धनं नास्ति तस्याः विवाहः कथं वा कुर्मः यदा पुत्र्या ऋषितुपन्ना तदा वैद्यायाः सूचनानुसारं वयं तां त्यक्तवन्तः अधुना तु अस्माकम् इतोपि दयनीय स्थिति वर्तते अधुना तु आरुषि भवती अत्र भवान् बहु कष्टम् अनुभवति अहं किञ्चित् सहायं करोमि पुत्री क्षम्यताम् अहं भवत्या विषये एवम् आचरामि धिक्माम् भवती तु सर्वदा साहाय्यं करोति अधुना अहं ज्ञातवान् पुत्री कदापि भारस्वरूपा न भवति अहो सौभाग्यम् आरुषि सदृशी पुत्री मम गृहे आगता इदानीम् अहं सम्यक् परिश्रमं कृत्वा भवतीं पाठयिष्यामि पालयिष्यामि च